शेषाचल गरुडाचल वृषभाचल नारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधि वीधि गुणसाभरण सत्त्वनिधि तत्त्वनिधि भक्ति गुणपूर्ण श्रीशैलपूर्ण गुणवशं वद परमपुरुष कृपापूर विभ्रमदतुङ्ग शृङ्गगणद्गगन गङ्गा समालिङ्गितस्य सीमातिग गुणरामानुजमुनिनामाङ्कित बहुभूमाश्रय सुरधामालय वनरामायत वनसीमा परिवृत विशङ्कटतट निरन्तर विजृम्भित भक्तिरस निर्झरानन्तार्याहार्य प्रस्रवणधारापूर विभ्रमद सलिलभरभरित महातटाकमण्डितस्य कलिकर्दममलमर्दन कलितोद्यम।